जगायासु दासश्चर्यपो यास्त्रः अग्निज्ञा गर्भं ददिरे विरूपास्तानापस्सर्गस्यो न भवन्तु यातागं राजावर्णो यातिमध्ये सत्यान्टुते अपपश्यं जनानाम् मधुश्रुतस्वजयो याः पावकास्तानापस्सर्गस्यो न भवन्तु ॐ दन्तिशुक्रास्तानापस्सर्गस्यो न भवन्तु शिवेन मा चक्षुषा पश्यता पश्चिवयातनवोपसत्पृशतत्वतं मे सर्वागुम् अग्नेगुं प्रप्सुतो हुवेवो मयि वत्सो बलमोजो निदत्ता पवमानस्तु वर्जनः पवित्रेण विदर्शनिः यः पोदास पुनातमा पुनन्तमा देवधनाः शुक्रेण देवतेत्यत् अग्ने कृत्वा घृतोगं धन यत्ते पवित्रमर्जिषि अग्नेऽपिततमन्तरा ब्रह्मदेन पुनेमहे उदाभ्यां देवसविदः पवित्रेण सवेन च पुनदे देव्यागात् यस्यै बह्वेस्तनवो वीतः पृष्टाः तयामदन्तस्ततमाध्येषु वयकुस्यामवदयो रयीनां वैश्वानरो रश्मिभिर्मा पुनातु वाधः प्राणेने शिरोमयो भूः ध्यावा पृथिवी पयसा पयोभिः वृदाभरी यज्ञे मा पुनीताम् बृहद्भिः सवितस्रुभिः वरशिष्टैर्देवमन्मभिः अग्ने तक्षैः पुनाहिमा येन देवा अपुनुता येनापो दिभ्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः सम्पृदकं रसं सर्वगं स भूतमश्नादि क्वचिदं माधरिष्वना पावमानेर्यो अध्येति ऋषिभिः सम्पृदकं रसं तस्मै सरस्वती दुहे क्षिप्रह्म पुनीमहे इन्द्रस्तुनेति सह मा पुनातो सोमस्वस्ताभ्यां वृणाभिः पुनातु मा जातवेदामोऽध्ययञ्चा पुनातु भूर्भुवस्तुवः तच्चं ज्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वमेधजं तन्नो अस्तु धिपतेः तन्तु समस्तमङ्गलावाप्त्यर्थं समस्तदुरितोपशान्त्यर्थं महागणपति प्रसादेन ज्ञानवैराग्यसिद्ध्यर्थं सिद्धिविनायक होमं करिष्ये होमं करिष्ये आयवे नमः ॐ कुबेराय नमः ॐ ईशानाय नमः ॐ कृष्णये नमः।